प्राद्वहः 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 परेर्मृषः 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 व्याङ्परिभ्यो रमः व्याङ्परिभ्यो रमः व्याङ्परिभ्यो रमः उपाच्च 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 विभाषाकर्मकात् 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 बुधयुधनशजनेङ् पृद्रुसृभ्योणेः बुधयुधनशजनें पृद्रुसृभ्योनेः बुधयुधनशजनें पृद्रुसृभ्योनेः निगरणचलनार्थेभ्यश्च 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 अणावकर्मकाच्चित्तवत्कर्तृकात् अनावकर्मकाच्चित्तवत्कर्तृकात् अनावकर्मकाच्चित्तवत्कर्तृकात् न पादम्याङ्यमाङ्यसपरिमुहरुचिनृतिवदवसः न पादं यान्यमान्यसपरिमुहरुचिरुतिवदवसः न पादं यान्यमान्यसपरिमुहरुचिरुतिवदवसः वाक्यशः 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 द्युद्भ्यो लुङि द्युद्भ्यो लुङि द्युद्भ्यो लुङि वृद्भ्यस्य सनोः वृद्भ्यस्य सनोः वृद्भ्यस्य सनोः लुटि च क्लृपः लुटि च क्लृपः लुटि च क्लृपः भूवादयः क्रीडोऽनुवेः पादं म्रियते प्राद्वहस्त्रयोदश भूवादयः क्रीडोऽनुवेः पादं म्रियते प्राद्वहस्त्रयोदश भूवादयः क्रीडोऽनुवेः पादं म्रियते प्राद्वहस्त्रयोदश इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे प्रथमाध्याये तृतीयः पादः।